सिद्धकुञ्जिकास्तोत्रम् शिव उवाच ॐ शृणुदेवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डिजापशुभो भवेत् न ना कवचं नार्गलास्तोत्रं किलकं न ना रहस्यकं न ना सूक्तं नापिधानञ्च न ना नासो न ना च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन पार्वती, मारणं मोहनं वश्यं स्तम्भो चट्टाज्ञादिकं पाठमात्रेण संसिधेत् पुञ्जिकास्तोत्रमुत्तमं अथ मन्त्र ॐ ऐं क्लीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं हुं क्लीं जुं स ज्वालय ज्वालय ज्वल प्रज्वल प्रज्वल ऐं क्लीं चामुण्डाय विच्चे ज्वलं हं सं लं क्षं फट् स्वाहा इति मन्त्र नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिने नमः कैटभहारिणे नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निःशुम्भासुरघातिनि जाग्रतं हि महादेवे जपसिद्धं कुरुष्व मे ऐं कारि सृष्टिरूपाय ह्रीं प्रतिपालिका क्लीं कामरूपिन्ने, बीजरूपे नमोऽस्तु ते चामुण्डाचण्डघाती च चा। एकारि वरदायिनी विचै चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीं धुं धुर्जटे पत्नी वां वीं उं वागधीश्वरी क्रां क्रीं क्रूं कालिकादेवी शां शीं शुं मे शुम्भकुरु हुं हुं हुङ्कारूपिणे जं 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 जम्भनादिनी जम जम भ्रां भ्रीं भ्रूं भद्रे भवान् नैते नमो नमः अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं धीजाग्रं ध्रीजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पुं पार्वती पार्वतीपूर्णा खां खीं खुं खेचरी तथा शां श्रीं षं देव्या मन्त्रसिद्धि कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्य गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिरन्निरोदनं यत्तथा इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रं सम्पूर्णम्